नमः संस्कृताय साथियों, स्वागत है आप सबों का सरल संस्कृत संभाषण यूट्यूब चैनल पे। सांप्रतम सुधर्मा श्रूयन्त। कांग्रेस शासक गृहे पंचकोटि धन। हरियाणा प्रदेशस्य शासकस्य पूर्वशासकस्य च गृहयो राष्ट्रियान्वेषणदलम् आक्रमणम् अकरोत्। अत्र पंचकोटिरूप्यकाणि विदेशनिर्मित सशस्त्राणि शतं मद्यकुप्यः लब्धाः इति अधिकारिणः असूचयन्। अक्रम खनि आरोप प्रकरणे कांग्रेस शासकः सुरेंद्र पन्वा राष्ट्रीय लोकदलस्य पूर्वशासकः दिलबाग सिंह इत्येतयोः गृहयोः तयोः सहचराणां संबंधितेषु स्थलेषु अन्वेषणदलम् अन्वेषणं कुर्वत् वर्तते। पृथ्वी विज्ञान योजना अनुमोदिता। नवदेहली। भारत सर्वकारस्य सर्वव्यापी योजना पृथ्वी विज्ञान इत्येतस्य 97,अधिक 740 धनस्य निवेशनम् अनुमोदितुं केंद्र सचिव संपुटं शुक्रवासरे निर्णयं स्व्यकरोत्। अस्यां योजनायां पंचोपयोजनाः संपृक्ता। वातावरणं समुद्र योजना, तंत्रज्ञान प्रतिकृतयः संसाधनाः तथा तंत्रज्ञानं, ध्रुव विज्ञानं, क्रियोस्फियर संशोधनं, सेस्मोलॉजी तथा जियो विज्ञानम् अत्रांतर्गताः पृथ्वी योजनायाः लक्ष्यं तु पृथिव्याः समग्र परिशीलनम् एव। श्रोतारः अग्रेसरामः। नास्ति आक्षेपः। नवदेहली। भारतीय मल्लयुद्ध प्रतिष्ठानस्य अध्यक्षस्थानात् संजय सिंहः निर्गच्छेत्। अन्येषां पदाधिकारिणां विषये मामकीनः आक्षेपो न वर्तते इति मल्लयुद्ध विशारदा साक्षी मल्लिक अब्रवीत्। इतः प्राक् अध्यक्षस्थाने स्थितस्य ब्रजभूषणवर्यस्य विरोधे मल्लयुद्धपद्धत्यै तीव्र प्रतिभटना कृता आसीत्। अतः केंद्र सर्वकार तत्स्थाने संजय सिंहं न्यायोजयत्। परं सोऽपि ब्रजभूषणस्य आप्त एवेति मल्लयुद्धपटुः आक्षेपानुवर्तितः अभवत्। इतः परं सर्वान् पदाधिकारिणः विरुन्धन्ति साक्षी मलिक अधुना स्वनिर्णयं परिवर्त्य केवलं संजय सिंहस्य पदच्युतये आगृह्णन्ति। यदि संजय सिंहम् अतिरिच्य पदाधिकारिषु यः कोऽपि अध्यक्षः भवति चेदपि नास्त्याक्षेप इति अब्रवीत्। श्रोतारः अग्रेसरामः। कांग्रेस पक्षं प्राविशत्। नवदेहली। आंध्र प्रदेश राज्यस्य मुख्यमन्त्रिणः वै.एस्. राजशेखर रेड्डी वर्यस्य सोदरी वै.एस्. शर्मिला गुरुवासरे कांग्रेस पक्षं प्राविशत्। प्रवेश कार्यक्रमे कांग्रेस पक्षस्य राष्ट्राध्यक्षः मल्लिकार्जुन खर्गे वर्य के.सी. वेणुगोपालश्च उपस्थितो आस्तम्। पक्ष प्रवेशमनन्तरं भाषमाणा सा अस्माकं पक्षं कांग्रेस पक्षेण सह मेलितुं सन्तोषम् अनुभवामि। इतः परम् अस्मत्पक्षः कांग्रेस पक्षस्य भागो भवति। वै.एस्. शर्मिला अविभक्तांध्र प्रदेशस्य भूतपूर्व मुख्यमन्त्रिणा वै.एस्. राजशेखर रेड्डेः पुत्री वर्तते। भूतपूर्वे निर्वाचने शर्मिलया कांग्रेस पक्षाय प्रोत्साहः दत्तो वर्तते। अग्रेसरामः। नवदेहली। भारतीयानां रक्षणाय सर्वक्रमः। कतार मध्ये गुप्तचर्यारोपे दण्डनं प्राप्तवताम् 8 नौसेनायाः पूर्वाधिकारिणां परतया वादं कृत्वा तेषां बन्धमुक्तये प्रयत्नः करिष्यते। आवेदनं कर्तुं मासद्वयस्य कालावकाशो वर्तते इति भारतस्य विदेशांग सचिवालयः सूचयत्। तस्य परिष्करणेन कारावासदण्डः घोषितः। एतत् दण्डनं निष्कासयितुं प्रमाणे न्यूनीकर्तुं वा न्यायालयं विज्ञप्तिं कर्तुम् अवकाशो वर्तते। अतः दण्डन प्रमाणस्य न्यूनीकारयितुं सर्वप्रयत्नोऽस्माभिः क्रियमाणः अस्ति इति विदेशांग सचिवालयो वदति। श्रोतारः अग्रेसरामः। प्रतिभूत्वं नास्ति इति आक्रमणं लास वेगास अमेरिका स्वस्मये प्रतिभूत्वं प्रदातुं निराकरोत् इति आरोपी कश्चन न्यायाधीशस्योपरि एव आक्रमणम् अकरोत्। एषा घटना अमेरिकाया लास वेगास नगरस्य न्यायालये प्रवृत्ता।
डियोगरा रेड्डी नामकः आरोपी स्वस्य विचारणायां तस्य प्रकरणस्य न्यायाधीशा मेरी होल्ड्स प्रतिभूत्वं दातुं निराकरोत्। तदा एषः न्यायाधीशायाः उपरि मर्कटीव कूर्दनम् अकरोत्। अनुक्षणं तत्रस्थाः आरक्षकाः एतम् अबध्नन्। श्रोतारः अग्रे सरामः। तुवरधान्यस्य क्रयणाय वैवसे नवदेले कनिष्ठं सहकारमूल्यमुत विपणिमूल्येन कृषकैः साक्षात् तुवरधान्यं क्रेतुं केन्द्रसर्वकारः नूतनं वेबसाइट प्रारभत। केन्द्र सहकार सचिवः अमित शाह गुरुवासरे तुवरधान्यक्रयणाय वेबसाइट www.e-समृद्धि.in पोर्टल लोकाय अर्पयत्। एतेन तुवरधान्यस्य अधिकतया वर्धयन्तु कर्णाटक प्रान्तस्य कलबुर्गी मण्डलस्य कृषकाः आनुकूल्यं प्राप्नुवन्ति। आहार भद्रतायै अधिकं संग्रहं कर्तुं केन्द्र सर्वकारः एतत् पोर्टल द्वारा कृषकैः तुवरधान्यस्य विक्रयणं करिष्यन्ति। श्रोतारः अग्रे सरामः। दुर्ग भेदनं भारतगणे केप्टाउन द अफ्रीका ऐतिहासिक क्रिकेट स्पर्धा सरणिः विजेतव्या एव इति दक्षिणाफ्रिकां गतः भारतस्य क्रीडालुगणः सरणि विजयं न प्राप्तवान् चेदपि नैकाः साधनाः संसाध्य भारतं मातृभूमिं प्रत्यागच्छत्। केप्टाउन मध्ये प्रवृत्तायां महत्वपूर्णायां द्वितीय स्पर्धायां हरिण गणं भारत गणः द्वितीय दिने मृगयां कृत्वा सप्तस्तोभनैः विजयम् असाधयत्। भारत गणः 31 वर्षेषु एव प्रथमवारं केप्टाउन क्रीडाङ्गणे विजयं प्राप्नोत्। 93-नवदशतम वर्षतः आद्यपर्यन्तं सप्तस्पर्धासु भारतं भागी अभवत्। एतां स्पर्धां विहाय भारतं 4 स्पर्धासु पराभवं प्राप्तवत् आसीत्। भारत दक्षिण अफ्रीकयोः मध्ये स्पर्धेयम् इतिहासे एव अत्यन्तम् अल्पसंख्यया कन्दुकक्षेपणेन समापित स्पर्धा सञ्जाता। अस्यां स्पर्धायां 240-60 कन्दुकक्षेपणं पञ्जीकृतम्। एतावता पूर्वं 32-नवदशतमे वर्षे ऑस्ट्रेलिया दक्षिण अफ्रीकयोः मध्ये मेलबोर्न क्रीडाङ्गणे प्रवृत्त स्पर्धायां 55-600 वारं कन्दुकक्षेपणं कृतम् अवर्तत। 92 वर्षानन्तरं सः इतिहासः अस्मिन् वर्षे भञ्जितः। श्रोतारः अग्रे सरामः। राम भक्तिः दक्षिण अफ्रीकां विरुद्ध द्वितीय स्पर्धायाः प्रथम दिनस्य क्रीडा संदर्भे भारतीय क्रिकेट क्रीडालु विराट कोहली क्रीडाङ्गणे श्रीराम भक्तिं प्रादर्शयत्। राम सिया राम इति गीते ध्वनिवर्धके श्राविते हस्तनमनं कृतवान् विराट। ततः धनुर्बाण पाणिः राम इव स्थित्वा जनान् आकर्षत्। एतद् दृश्यं सामाजिक अंतर्जाले प्रसार्यमाणं वर्तते। श्रोतारः अग्रे सरामः। समुद्रान्तः द्वारकां गच्छामः। भारतदेशे अद्यं जलान्तर्गामी प्रवासोद्यमम् आरब्धुं गुजरात सर्वकारः निर्धारम् अकरोत्। श्रीकृष्णेन निर्मितम् इति विश्वस्तस्य निमज्जितस्य द्वारकानगरस्य अवशेषाः समुद्रान्तः वर्तन्ते इति कथ्यमानस्य समुद्रस्य समीपे एव एषा योजना आगामिनो दीपावली पर्वणः सन्दर्भे कार्यरूपं प्राप्स्यति इति कथ्यते। द्वारका नगरं भगवान् श्रीकृष्णः अनिर्मात् इति हिन्दूनां विश्वासः। तेषाम् एतत् पवित्रं स्थलं च। अतः अत्र प्रवासोद्यमस्य अभिवृद्धिः करिष्यते। अस्यां योजनायां प्रवासिभ्यः 100 मीटर गभीरे कूर्दनं कर्तुम् अवकाशः कल्पयिष्यते। तेन कारणेन ते द्वीपस्य समीपे विद्यमानं समुद्रान्तराले विद्यमानं सौन्दर्यस्य आस्वादनं कर्तुं प्रभविष्यन्ति। एषा योजना अग्रिमे जागतिक वेब फ्रंट समावेशे अधिकृततया घोषयिष्यति। अस्यां योजनायाम् उपयुज्यमानं जलान्तर्गामी मार्गं
पंचत्रिंशत् टन भारयुतं भवति। तत् 30 यात्रिणो नेतुं सामर्थ्ययुतं भवति। 24 यात्रिणः वातायन समीपे उपविश्य समुद्रस्य सौन्दर्यम् अनुभविष्यन्ति। एषा योजना गुजरात राज्यस्य प्रवासोद्यमम् इतोपि वर्धयिष्यति इति गुजरात प्रवासोद्यमस्य निर्देशकः सौरभः पर्दी अकथयत्। श्रोतारः, अग्रे सरामः। आफ्रिका चित्रक शिशुत्रयम् भोपाल विशेष योजनायाः अंगतया आफ्रिका खण्डस्य नमीबिया देशात् भारतं प्रति आनीतेषु चित्रकेषु आशा नाम्नी कुनो राष्ट्रीयोद्याने 3 शिशुभ्यः जन्म अदात्। एतेन कुनो अभयारण्ये चित्रक संस्था 18 समजायत। अरण्य विभागस्य सचिव भूपेन्द्र यादव ट्वीट कृत्वा वन्यप्रेमिणां सन्तोषदायकोऽयं विचारः चित्रक योजनायाः यशसः संकेतोऽयम्। प्रधानिनो नरेन्द्र मोदी वर्यस्य परिसर समतोलनं महत्वाकांक्षी ध्येयं साकारीकर्तुम् एकं पदम् अग्रे स्थापितमिति असूचयत्। नूतनः अग्रे सरामः। मोदिना स्नार्कलिंग कवरति लक्षद्वीपः। लक्षद्वीपे विविधाभिवृद्धि योजनाभ्यः चालनां दत्तवान्। प्रधानी नरेन्द्र मोदी वर्यः तत्र समुद्रे जल विहारम् अकरोत्। तत्र स्नार्कलिंग कृत्वा चित्राणि ट्विटर विभागे प्राकाशयत्। स्नार्कलिंग तंत्रेण समुद्रस्य उपरि भागात् एव अन्तःस्थानं जलचराणां वीक्षणं क्रियते। समुद्रे अहं स्नार्कलिंग अकरवम्, तत् मां रोमाञ्चितम् अकरोत्। जलक्रीडासक्तः एकदा वा लक्षद्वीपं गच्छेयुः। अत्र प्रदेशः आह्लादकरो वर्तते इति प्रधानी ट्वीट कृतवान्। श्रोतारः, अग्रे मित्राणि, भवन्तः मोदीवर्यं द्रष्टुं शक्यन्ते समुद्रतले। तुष्टीकरणं कुटिल राजनीतेः अपत्यम्। कुटिल राजनीतेः अपत्यानि बहुनि, येषु अन्यतमं तुष्टीकरणं। तच्च अल्पसंख्यकानां कुत इदं प्रवृत्तम् इति पृष्टः स्पष्टं वदति। मतार्जनाय इति मतार्जनैकदृष्टयो राजकीय नेतारो नूतनान् मार्गान् अन्विष्यन्ति। सम्प्रति कर्णाटके तुष्टीकरणस्य पराकाष्ठा दरीदृश्यते। सिद्धरामय्य नेतृकः सर्वकारः अल्पसंख्यकानाम् अभिवृद्धये 10,000 कोटि रूप्यकाणाम् अनुदानं दास्यति इति वार्ता बहुसंख्यकेषु अपि सन्ति निर्धनाः। तान् अनादृत्य एषः उपक्रमो न्यायं बाधते। अल्पसंख्याक बहुसंख्याकयोः भेदिका राजनीतिर्मतार्जनाय एव प्रवृत्ता। ये तस्याः दाशायन्ते ते तुष्टीकरणनीतिं शरणीकुर्वन्ति। इस्लामीय देशेषु अपि एतावत् तुष्टीकरणं नोपलभ्यते। मोदीवर्य दृष्ट्या चतस्र एव जातयः सन्ति। ते सन्ति विभक्ताः, युवानः, महिलाः, निर्धनाः, कृषकाश्चेति। एष आलोचनाक्रम एव भारतस्य त्राता भवति। किन्तु जागतिक जनगणनां निःश्रयणीं मन्यमानाः नेतारो मोदीवर्यस्य आलोचनाक्रमं नेच्छन्ति। इतः पूर्वमेव नाना जातिषु विभक्तान् जनान् पुनर्विभज्य ते स्वार्थं समीहन्ते इति एतत् हि दौर्भाग्यं। श्रोतारः, अग्रे सरामः। मित्राणि, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह। श्वः तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्।